ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अत्र विषयः बहूनि दिनानि अतीतानि इति किञ्चित् विषयं प्रस्तूय प्रकृतं ಅಂದರೆ ಪ್ರಕೃತ ವಿಷಯಂ ಪ್ರಸ್ತೂಯ ಪ್ರಕೃತ ಭಾಷ್ಯಭಾಗಂ ಪಠಿಷ್ಯಾವः। ವಿಷಯಸ್ತು ಆತ್ಮ ಶ್ರೋತಾಮಂತ ಇತ್ಯಸ್ತಿ ಕಿಂ ಆತ್ಮ ವಸ್ತುತಃ ಶ್ರೋತಾಮಂತ ನವ ವಸ್ತುತಃ ಶ್ರೋತಾಮಂತ ನವ ಪೂರ್ವಪಕ್ಷಿ ಬ್ರೂತೆ ಸತ್ಯಂ ಆತ್ಮ ತು ಶ್ರೋತಾಮಂತ ಇತಿ सिद्धांती ब्रूते न श्रोतामंता चेत अनित्यो भवति। तथापि अनित्यो भवति चेत श्रुतेर्वाक्यं श्रोतृत्वं आत्मनः श्रोतृत्वं वर्णयति। आत्मा श्रोता इत्यपि उपनिषद् ब्रूते। श्रोतृत्वम् अनित्यम् इति अनुभवसिद्धः एव। सर्वलोक अनुभवसिद्धः श्रोतृत्वं मंतृत्वम् इति अनित्यम्। कुतः कदाचित् श्रोता भवति, कदाचित् मंता भवति, कदाचित् द्रष्टा भवति, विविध इन्द्रियैः सह संयोगेन विविधरूपेण जानाति। सदा एकरूपस्तु न तिष्ठति। अतएव श्रोतुः नित्यत्वं न भवति इति अनुभवसिद्धम्। किन्तु उपनिषद् ब्रूते आत्मा श्रोता इति कथं युज्यते? विरोधो न भवति किम्? अत्र 66 षट्षष्टितम भाष्यभागम् एकदा पठित्वा अग्रे गच्छामः। अत्र काणादादयः पश्यन्ति पक्षप्राप्तेनैव श्रोतृत्वादिना आत्मा उच्यते। आत्मा अत्र श्रोतामन्ता इत्यादि उच्यते। आत्मा उच्यते श्रोतामन्ता इत्यादि। आत्मा श्रोतामन्ता इत्यादि उच्यते पक्षप्राप्तेनैव श्रोतृत्वादिना। किमर्थं श्रोतामन्ता उच्यते? यस्मात् आत्मनः श्रोतृत्वं पक्षतः एव प्राप्तं, न तु नित्यं। पक्षतः इत्युक्ते आंशिकः, कदाचित् भवति कदाचित् न भवति इति। पक्षतः एव श्रोतृत्वमस्ति, सदातन श्रोतृत्वं नास्ति। सदातन श्रोतृत्वं नास्ति, पक्षतः एव श्रोतृत्वम् इति काणादादयः मन्यन्ते। किं कारणं? ते कारणमपि ब्रुवन्ति। संयोगजत्वं अयौगपद्यत्वं च। संयोगजत्वम् इत्युक्ते इन्द्रियैः सह संयोगेन विषयैः सह संयोगेनैव श्रोता भवति। सदा विषय संयोगः कदाचित् न भवति, सदा न भवति, कदाचिदेव भवति। एवं किल? कदाचित् भवति कदाचित् न भवति। अतएव अनित्यत्वमेव। द्वितीयं कारणम् अयौगपद्यं। यौगपद्यम् इत्युक्ते यदि श्रोतामन्ता विज्ञाता इत्यादयः श्रोता द्रष्टा इत्यादयः युगपत् न भवन्ति। एकैकशः अयौगपद्यम् इत्युक्ते एकैकशः क्रमेण एव भवन्ति। सर्वेषां युगपत्वं नास्ति। च ज्ञानस्य आचक्षते। ज्ञानस्य एकैकशः एव ज्ञानस्य प्रवाहः जायते। शब्दज्ञानं रूपज्ञानम् इत्यादिकं। यौगपद्यं नास्ति। दर्शयन्ति च। एतस्य किमुच्यते? प्रमाणभूतं वाक्यमुदाहरन्ति, अनुभवम् उदाहरन्ति। दर्शयन्ति च अन्यत्र मनः अभोवं नादर्शमिति। मनः यदा अन्यत्र भवति द्रष्टुं न शक्नोति। अनेन किं ज्ञायते? दर्शनं सदा नास्ति, कदाचित् भवति कदाचित् नास्ति इत्यादि। ಈಗ एतत्तु संयोगजन्यज्ञानाय उदाहरणमुक्तं बृहदारण्यकवाक्यम्। अयौगपत्याय उदाहरणमुच्यते युगपत् ज्ञान अनुत्पत्तिर्मनसो लिंगम् इति न्यायसूत्रं ब्रूते युगपत् ज्ञानं नोत्पद्यते
सर्वेषां पदार्थानां सर्वैरिन्द्रियैः युगपत् ज्ञानं न जायते तेन ज्ञानस्य मनसो लिङ्गं तत् लिङ्गस्य मनसः सूचकं भवति मनः युगपत् न ज्ञातुं न शक्नोति एकैकशः क्रमेण जानाति अनेन किं सिद्ध्यति श्रोतृत्वादयः पक्षेण इव प्राप्ताः न तु नित्याः इति ब्रूते पूर्वपक्षे अधुना एतत्तु मध्ये भाष्यकाराणां व्याख्यानमिदं मध्ये चर्चा मध्ये भाष्यकारः किञ्चित् ब्रूते तदनन्तरं पूर्वपक्षे इति वाक्यमस्ति पश्य तत्र पुनश्चर्चा अनुवर्तते पूर्वपक्षे भवत्वेवं पूर्वपक्षे भूते अस्तु नाम किं तव नष्टं यद्येवं स्यात् एवम् इत्युक्ते श्रोतृत्वादयः अनित्याः यदि अनित्याः किं तव नष्टं श्रोतृत्वादयः न तु आत्मनः स्वरूपभूताः न नित्याः श्रोतृत्वं मंतृत्वम् आदयः नित्या न भवन्ति किन्तु कादाचित् काः एव भवन्ति क्रमेण आयान्ति गच्छन्ति च एवं मते सति एवम् अङ्गीकृते सति किं तव नष्टं भवतु नाम सिद्धान्ति भूते अस्तुवेवं तव इष्टं चेत् अस्तु नाम किन्तु श्रुत्यर्थस्तु न भवति नायं श्रुत्यर्थः श्रुति आत्मनः श्रोतृत्वादीनां नित्यत्वमेव ब्रूते श्रुति आत्मनः श्रोतृत्वादयः श्रोतृत्वादीनां नित्यत्वं ब्रूते अनित्यत्वं यदि भवान् मन्यसे तत्तु तवैव व्यक्तिगत अभिप्रायः न तु श्रुतेः तात्पर्यं श्रुतिस्तु आत्मनः श्रोतृत्वादीनां नित्यत्वं मन्यते नित्यत्वं कथं युज्यते अधुनैव विचारितं काणादादयः मन्यन्ते इति काणादादयः किं मन्यन्ते संयोगेन जातं ज्ञानं श्रोतृत्वादिज्ञानं संयोगेन जायते युगपत् न जायते क्रमेण जायते अतएव नित्यत्वं भवितुं न शक्यते तर्हि श्रुत्यर्थस्तु नित्यश्चेत् अनुभवविरुद्धं युक्तिविरुद्धं भवति इति पूर्वपक्षिणः अभिप्रायः किं न श्रोता मन्ता इत्यादि श्रुत्यर्थः पूर्वपक्षी भूते आत्मा श्रोता मन्ता इत्युक्तं किम् अयं श्रुत्यर्थो न भवति अत्र पश्य परस्परविरुद्धम् आत्मनः श्रोतृत्वादयः नित्यस्वरूपाः इति पूर्वसिद्धान्ति ब्रूते किन्तु पूर्वपक्षी मन्यते अनित्या इति तदेव उपनिषत् वाक्यम् उभावपि अन्यथा व्याकृतः पश्य न सिद्धान्ति ब्रूते न श्रोता न मन्ता इत्यादि वचनात् आत्मा श्रोता मन्ता न भवति इत्यपि वचनमस्ति आसि सिद्धान्ति ब्रूते आत्मनः श्रोतृत्वं नित्यत्वमिति पुनरपि ब्रूते न श्रोता न मन्ता इति एवं विरोधो भवति न किम् उभयोः समन्वयः कथं पूर्वपक्षी गृह्णाति आत्मनः श्रोतृत्वम् अस्ति इति आत्मनः श्रोतृत्वम् अङ्गीकरोति काणादादयः आत्मनः श्रोतृत्वादित्वम् अङ्गीकरोति किन्तु अनित्यम् अङ्गीकरोति किन्तु श्रुति आत्मनः श्रोतृत्वं नित्यं ब्रूते अन्येन वाक्येन न श्रोता न मन्तापि ब्रूते तर्हि समन्वयः कथं सिद्धान्ति ब्रूते न श्रोता न मन्ता नीनु त्वम् आत्मनः श्रोतृत्वमन्तृत्वादीनाम् अनित्यमेव त्वम् अङ्गीकरोषि पूर्वपक्षे सिद्धान्ति ब्रूते श्रुतिवाक्यं तु श्रोतृत्वं निषेधति च श्रोतृत्वं नित्यम् अङ्गीकरोति निषेधति च अयं विरोधः श्रोतृत्वादीन् निषेधति किन्तु नित्यत्वमपि अङ्गीकरोति उभावपि कथं सङ्गच्छेते इति विचारः करणीयः अत्र एतद्दृष्ट्वा पूर्वपक्षे किं ब्रूते अनित्यम् अङ्गीकरोति अनित्यत्वमेव आत्मनः इति
तर्हि न श्रोता न मन्ता इति निषेधवाक्यमस्ति। निषेधवाक्यस्य अर्थं कथं करोति पूर्वपक्षी? निषेधवाक्यस्य अर्थम् एवं करोति, आत्मनः श्रोतृत्वादयः अनित्याः, कदाचित् श्रोता कदाचित् न भवति। अत्र यन्निषेधवाक्यमस्ति न श्रोता न मन्ता इति, निषेधवाक्यस्य अर्थं कदाचित् न भवति कदाचित् भवति इति एवं गृह्णीयात् इति पूर्वपक्षे ब्रूते। कदाचित् श्रोतृत्वं न भवति, अत एव उपनिषद् ब्रूते न श्रोता न मन्ता इति। उपनिषदः वाक्यं श्रोतृत्वादीनां निषेधकवाक्यं कथं गृहीतव्यम् इति पूर्वपक्षी कथं गृहीतव्यम् इत्युक्ते, कदाचित् ज्ञातृत्वं नास्ति कदाचित् श्रोतृत्वं नास्ति कदाचित् अस्ति इति एवमर्थे गृहीतव्यम् इति, अस्मिन् अर्थे गृहीतव्यं न। सिद्धान्ति ब्रूते तत् विरोधः न। पाक्षिकत्वेन पूर्वपक्षी ब्रूते पाक्षिकत्वेन श्रोतृत्वं प्रत्युक्तमिति। पाक्षिकत्वेन श्रोतृत्वमस्ति इति भवता उक्तं, तदेव अधुना यत् विस्तरेण मयोक्तं तदेव पूर्वपक्षी अत्र भूते ननु पाक्षिकत्वेन प्रत्युक्तं। पाक्षिकत्वेन किं? श्रोतृत्वादिकं। श्रोतृत्वं पाक्षिकत्वेन प्रत्युक्तमित्युक्ते प्रतिवचनं दत्तं। प्रत्युक्तमिति कदाचित् खण्डनार्थे निषेधार्थे अपि निरासार्थे अपि उच्यते। प्रतिवचनम् इत्युक्ते निरासः अर्थः, कदाचित् केवलं प्रतिवचनमर्थम्। अत्र प्रतिवचनं ननु पाक्षिकत्वेन प्रत्युक्तं त्वया इत्युक्ते सिद्धान्तिना अत्रैव उक्तं, पक्षप्राप्तेन श्रोतृत्वादिना आत्मा उच्यते इति पूर्वं। पाक्षिकत्वेन श्रोतृत्वमस्ति, अत एव निषेधः युज्यते इति। सिद्धान्ति अधुना आयाति न नित्यमेव श्रोतृत्वाद्यभ्युपगमात्। यदा नित्यं श्रोतृत्वादयः नित्यस्वरूपाः यदा अङ्गीक्रियन्ते, निषेधवाक्यं कथं युज्यते? सिद्धान्ति ब्रूते। पूर्वपक्षी निषेधवाक्येन किं गृह्णाति? श्रोतृत्वम् उपदिशति, निषेधमपि करोति। आत्मनः श्रोतृत्वम् उपदिशति श्रुतिः, निषेधमपि करोति। अतयोः उभे अपि वाक्ये मिलित्वा एवं गृह्णाति, कदाचित् श्रोतृत्वं कदाचित् अश्रोतृत्वम् इति। सिद्धान्ति ब्रूते न, तत्र कदाचित् श्रोतृत्वं नास्ति, श्रोतृत्वस्य नित्यत्वमेव उक्तम्। सिद्धान्ति ब्रूते श्रोतृत्वस्य नित्यत्वमेव उक्तम्। नित्यत्वे उक्ते तर्हि कदाचित् श्रोतृत्वस्य निषेधः कथं संगच्छते? निषेधस्य विरोधो भवति। सिद्धान्ति ब्रूते न नित्यमेव श्रोतृत्वाद्यभ्युपगमात्। श्रोतृत्वमन्तृत्वविज्ञातृत्वादयः आत्मनः नित्यभूताः। न हि श्रोतुश्रुतेः विपरिलोपो विद्यते। अत्र श्रोतुः श्रुतेः लोपो नास्ति। लोपो नास्ति इत्युक्ते नित्यत्वम् उच्यते। अतएव अन्यवाक्येन निषेधकवाक्येन न श्रोता न मन्ता इति निषेधकवाक्येन अनित्यश्रोतृत्वं कथं गृह्णाति? सिद्धान्ति ब्रूते त्वं कथं गृह्णासि? अनित्यश्रोतृत्वं कथं गृह्णासि? न हि श्रोतुः श्रुतेः विपरिलोपो विद्यते इति श्रोतृत्वस्य नित्यत्वं ब्रूते आत्मनः। तर्हि पूर्वपक्षी भूते एवं तर्हि नित्यमेव श्रोतृत्वाद्यभ्युपगमे श्रुत्यनुसारेण श्रोतृत्वादीनां नित्यत्वे अभ्युपगते। वाक्यं पठामि अहम्। एवं तर्हि नित्यमेव श्रोतृत्वादि अभ्युपगमे प्रत्यक्षविरुद्धा भवति, श्रुतिविरुद्धमपि भवति। श्रुति न श्रोता न मन्ता इत्युक्तं श्रुत्या। श्रुति न श्रोता न मन्ता इति वदति, तेन श्रुतिवाक्यविरोधं भवति। श्रुतिरेव आत्मनः विरोधं करोति। श्रोतृत्वादीन् नित्यान् ब्रूते,
नित्यगुणान् ब्रूते पुनरपि न श्रोता न मन्तापि ब्रूते श्रुतिरेव श्रुतिवाक्येन विरुणद्धि द्वितीयञ्च अनुभवविरोधः कथम् अनुभवः कः पूर्वमेव कणादादिभिः उक्तं युगपत् ज्ञान अनुत्पत्तिः इत्युक्तं खलु युगपत् ज्ञानं कदाचिदपि न भवति श्रोता मन्ता विज्ञाता इति श्रोतृत्वं द्रष्टृत्वं श्रोता द्रष्टा सर्वैरिन्द्रियैरपि सर्वान् विषयान् युगपदेव जानाति किम् सर्वैरिन्द्रियैः सर्वान् विषयान् युगपत् न कश्चन जानाति एकैकेन इन्द्रियेण एकैकविषयमेव जानाति तेन युगपत् ज्ञानं नास्ति तेन किं भवति श्रोतृत्वादयः अनित्या एव भवितुमर्हन्ति अनित्यत्वम् अनुभवसिद्धं श्रुतिब्रूते नित्यमिति कथं संगतिः अज्ञानभावश्च यदा सर्वैरिन्द्रियैः सर्वान् विषयान् युगपदेव जानाति युगपत् ज्ञानोत्पत्तिः तद्भाष्यवाक्यं पठामि युगपत् ज्ञानोत्पत्तिश्चेत् तदा किं भवति अज्ञानभावः अज्ञानं नास्त्येव यदा अज्ञानं नास्ति इत्युक्ते सर्वज्ञो भवति इति सर्वैरिन्द्रियैः सर्वान् विषयान् युगपदेव जानाति चेत् अज्ञानं नास्ति सर्वज्ञ एव भवति आत्मनः कल्पितः स्यात् आत्मनः ज्ञानं नित्यज्ञानं कल्पितं भवति अत्र पूर्वपक्षी आत्मनः नित्यज्ञानं नाङ्गीकरोति आत्मनः ज्ञानं इन्द्रियसंयोगेन विषयसंयोगेनैव आत्मनि ज्ञानं जायते इति तार्किकानां सिद्धान्तः एतत् विस्तरेणैव विचारितं मन्ये पूर्वं विचारितं किम् अस्तु नाम तर्हि विस्तरं न करिष्ये संक्षेपेणैव उक्त्वा अग्रे गच्छामि अत एव युगपत् ज्ञानं न भवति अत एव ज्ञानम् अनित्यं ज्ञानम् अनित्यं यदा इन्द्रियाभिमानं भवति यदा विषयैः संयोगो भवति तदैव ज्ञानं जायते यदा विषयैः संयोगो न भवति इन्द्रियेषु अभिमानं न भवति तदा ज्ञानं न जायते अत एव अनित्यमेव अङ्गीकार्यम् अत एव श्रुति नित्यमिति कथं ब्रूते विरोधः भवति न किं तच्च अनिष्टम् अनुभवविरुद्धः श्रुतिवाक्यमेव अनुभवविरुद्धं श्रुत्यन्तरविरुद्धञ्च न श्रोता न मन्ता इति श्रुति ब्रूते श्रुत्यन्तरविरुद्धम् अनुभवविरुद्धञ्च सिद्धान्ति न उभयदोषोपपत्तिः उभयदोषस्य नोपपत्तिः तत्र नोभयदोषोपपत्तिः इत्युक्ते उभयदोषस्य नोपपत्तिः उभयमपि दोषं नायाति उभयदोषं किं युगपत् ज्ञानोत्पत्तिः सर्वैरिन्द्रियैः युगपदपि वेदनं तत्र युगपत् ज्ञानोत्पत्तिः एकदोषः अज्ञान अभावः द्वितीयदोषः अज्ञानी न भवति सर्वेपि ज्ञानिनो भवेयुः सर्वेपि जीवाः ज्ञानिनो भवेयुः सर्वेपि जीवाः सर्वान् विषयान् सर्वैरिन्द्रियैः सह युगपदेव जानीयुः तत् अनुभवविरुद्धम् उभयदोषमित्युक्ते उभयथा अनुभवविरोधः दोषः इत्युक्ते अनुभवविरोधः श्रुतेरर्थः अनुभवविरुद्धं श्रुतेरर्थः कल्पितः स्यात् तादृश अनुभवविरुद्धश्रुतेरर्थः श्रुतेरर्थस्य अवकाशो नास्ति उभयविधविरोधो नास्ति कुतः आत्मनः श्रुत्यादिश्रोतृत्वादिधर्मवत्वश्रुतेः दिस् इस् द क्लिञ्चिङ्ग् अयं तु निश्चायकं वाक्यम् आत्मनः श्रोतृत्वादि नित्यं ब्रूते श्रुति आत्मनः श्रोतृत्वं नित्यं भवति त्वं ब्रूषे पूर्वपक्षे किं ब्रूषे अनुभवविरुद्धम् इति यदि श्रोतृत्वादिकं नित्यं भवेत् तदा किं भवति सर्वैरिन्द्रियैरपि सर्वथा ज्ञानं भवेत् सर्वज्ञो भवेदिति अत्र ब्रूते आत्मनः श्रुत्यादि श्रोतृत्वादि धर्मवत्वश्रुतेः आत्मनः श्रुत्यादि श्रोतृत्वादि च श्रुति इत्युक्ते श्रवणं
ಶ್ರವಣಧರ್ಮಃ ಶ್ರೋತೃತ್ವಧರ್ಮಃ ಉಭಯಮಪಿ ಆತ್ಮನಃ ಸ್ವರೂಪಮೇವ. ಧರ್ಮವಿತ್ಯುಕ್ತೆ ಸ್ವರೂಪಂ. ಆತ್ಮನಃ ಸ್ವರೂಪತ್ವಾತ್ ನಿತ್ಯತ್ವಮಿತಿ. ಸ್ವರೂಪತ್ವಾತ್ ನಿತ್ಯತ್ವಂ ಕಥಂ ಯುಜ್ಯತೆ? ಸ್ವರೂಪಂತೇತ್ ನಿತ್ಯಂ ಭವೇತ್, ಕಿಂತು ನಿತ್ಯಂ ನ ಭವತಿ ಖಲು. ಅನಿತ್ಯಮೇವ ಅನುಭವೇ ಅಸ್ತಿ. ನಿತ್ಯತ್ವಂ ಕಥಂ ಅವಗಂತವ್ಯಂ? ಅನಿತ್ಯಾನಾಂ ಮೂರ್ತಾನಾಂ ಚ ಅತ್ರ ಸಸ್ಪೆನ್ಸ್ ಕರೋತಿ ಭಾಷ್ಯಕಾರः ಸ್ಪಷ್ಟಂ ನ ಬ್ರೂತೆ. ಕಿಂಚಿತ್ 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 ಪ್ರಕಟಯತಿ. ಸರ್ವಮಪಿ ಯುಗಪದೇವ ನ ಪ್ರಕಟಯತಿ. ಶನೈಃ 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 ಕಿಂಚಿತ್ ಕಿಂಚಿತ್ ಪ್ರಕಟಯತಿ. ಅತ್ರ ಕಿಂಚಿತ್ ಪ್ರಕಟಿತಂ, ತತ್ರ ಪುನರಪಿ ಸ್ಪಷ್ಟೀಕರಣಂ ಆಗಾಮಿ ಉಚ್ಯತೆ. ಪುನರಪಿ ಅಗ್ರೆ ಉಚ್ಯತೆ. ಅಗ್ರಿಮಭಾಷ್ಯಭಾಗೆ ಸ್ಪಷ್ಟಂ ಕ್ರಿಯತೆ. ಅತ್ರ ಪೂರ್ಣತಯಾ ಸ್ಪಷ್ಟಂ ನಾಸ್ತಿ. ಪಶ್ಯ, एतत् पठितं किम्? अस्तु. आत्मनः श्रुत्यादि श्रोतृत्वादि धर्मवत्वश्रुतेः आत्मनः श्रोतृत्वं श्रुति च. श्रुति इत्युक्ते श्रुति दृष्टि, श्रवणं दर्शनं स्पर्शनं. श्रवणदर्शनस्पर्शनमननविज्ञानादयः आत्मनः स्वरूपाः एव. धर्मवत्वम् इत्युक्ते स्वरूपवत्वं. नित्यधर्मवत्वम् इति वक्तव्यं. धर्मवत्वम् इत्युक्ते नित्यधर्मवत्वम्. नित्यधर्मत्वं ब्रूते आत्मा श्रुतिः. तदा किं भवति? सिद्धान्ति ब्रूते. पश्याग्रे अनित्यानां मूर्तानां च चक्षुरादीनां दृष्ट्यादि अनित्यमेव. सी आत्मा नित्यः अमूर्तः. अनित्यानां मूर्तानां च चक्षुरादीनां. चक्षुरादयः अनित्याः, मूर्ताः. मूर्ता इत्युक्ते साकाराः. मूर्ता इत्युक्ते मूर्ति इत्युक्ते आकारः. मूर्तिमन्तः मूर्तिमान् मूर्तम् उच्यते. अत्र पश्य, मूर्तिमान् मूर्तिमान् मूर्तः उच्यते. मूर्तिमान् इत्युक्ते मूर्तः इत्युक्ते साकारत्वम् इत्यर्थः, आकारवान् इत्यर्थः. अत्र अनित्यानां मूर्तानां च चक्षुरादयः इन्द्रियाः. चक्षुरादयः अनित्याः अतएव मूर्ताश्च. अतएव तेषां दृष्ट्यादि अनित्यमेव. चक्षुः मूर्तः. चक्षुः मूर्तं नपुंसकलिङ्गं. चक्षुः मूर्तं, तस्य दृष्टिरपि अनित्या. सि चक्षुरादीनां मूर्तानां दृष्ट्यादि. दृष्ट्यादि इत्युक्ते चक्षुरादि दृष्ट्यादि इति आदिशब्देन ग्राह्यं. चक्षुरादि इत्युक्ते चक्षुः, श्रोत्रं, स्पर्श, घ्राणम् इत्यादि अन्य इन्द्रियाणि. दृष्ट्यादि इत्युक्ते दर्शनं, श्रवणम् इत्यादिकम् इन्द्रिय अनुभवः. एवं अनित्यमेव. दृष्ट्यादि इत्युक्ते दर्शनादीनि अनित्यानि भवन्ति. कथं? ते मूर्ताः. इन्द्रियादयः इन्द्रियाणि मूर्तानि, विषयाश्च मूर्ताः. इन्द्रियाणि मूर्तानि साकारवन्ति, विषयाश्च साकारवन्तः. अतएव साकार इंद्रियैः साकार विषयैः संयोगः अनित्य एव भवति. श्री संयोग वियोग धर्मिणाम् इत्युक्तम्. संयोग वियोग धर्मिणाम् इंद्रियाणां विषयाणां च संयोग वियोग धर्मो अस्ति. विषयैः सह संयोगः पुनर्वियोगः. एवं इंद्रियाणां मूर्तानां मूर्तविषयैः सह संयोगो भवति, वियोगोऽपि भवति. संयोगवियोगः कुत्र भवति? कुत्र इत्युक्ते कस्मिन् प्रसंगे? मूर्तपदार्थानां मूर्तपदार्थेन भवति. मूर्तानां मूर्तैरेव संयोगः वियोगो भवति. अत्र अमूर्तस्य अमूर्तेन संयोगो वियोगो न भवति. आकाशस्य आकाशेन संयोगो वियोगो नास्ति. आकाशः अमूर्तः,
आकाशस्य एकः आकाशस्य अवयवः अमूर्तः अन्योवयवः अमूर्तः अमूर्तस्य अमूर्तेन संयोगो वियोगो न भवति सदा एकरूपत्वमेव अस्ति नित्यत्वं भवति संयोगवियोग इत्युक्ते अनित्यत्वम् अनित्यसम्बन्धो न भवति पुनरपि पश्य मूर्तस्य अमूर्तेन मूर्तं किं मूर्तः हस्तः मूर्तं पुस्तकं मूर्तः हस्तः मूर्तेन हस्तेन मूर्तस्य हस्तस्य आकाशेन संयोगः मूर्तस्य पुस्तकस्य आकाशेन संयोगः अनित्यं भवति किम् मूर्तस्य हस्तस्य आकाशेन संयोगः कदा भवति वियोगः कदा भवति हस्तः मूर्तः मूर्तस्य हस्तस्य आकाशेन संयोगो कदा भवति वियोगो कदा भवति संयोगवियोगौ न भवतः सदा संयोग एव अस्ति मूर्तस्य अमूर्तेन सदा संबंधो भवति संयोगवियोगौ न भवतः संयोगवियोगौ कस्य भवतः कयोर्मध्ये संयोगवियोगौ मूर्तस्य मूर्तेन सह मूर्तयोरेव मध्ये संयोगवियोगौ भवतः एवं किल अत्र तत् वाक्यं पुनरपि पठामि अनित्यानां मूर्तानां च चक्षुरादीनां दृष्ट्यादि अनित्यमेव संयोगवियोगधर्मिणां कुतः ते संयोगवियोगधर्मिणाः चक्षुरादयः संयोगवियोगधर्मिणाम् इति चक्षुरादीनां विशेषणं संयोगवियोगधर्मिणाम् इति समासः चक्षुरादीनाम् इति शब्दस्य विशेषणम् अनित्यानां मूर्तानां च संयोगवियोगधर्मिणां चक्षुरादीनाम् एवं वक्तव्यम् चक्षुरादीनां धर्मः कः संयोगवियोगधर्मः विषयैः सह संयोगो भवति वियोगोऽपि भवति तदा ज्ञानम् अनित्यं भवति किन्तु यथा दृष्टान्तः दीयते अनुभवं वर्णयित्वा दृष्टान्तं ब्रूते यथा अग्नेर्ज्वलनं तृणादिसंयोगजत्वात् अग्नेः ज्वलनं कदा भवति तृणसंयोगेनैव भवति तृणं तु साकारं मूर्तं तृणं तु मूर्तमेव अग्निना संयोगः अनित्य एव यथा अग्नेर्ज्वलनं तृणादिसंयोगजत्वात् अग्नि कदा ज्वलति इत्युक्ते तृणसंयोगेनैव ज्वलति तृणेन संयोगः कदाचित् भवति नित्यं नास्ति कदाचित् भवति यदा भवति तदा ज्वलति यदा वियोगो भवति तदा ज्वलनं समाप्तिमेति ज्वलनं नश्यति एवं तृणादिसंयोगजत्वात् तृणादिसंयोगेन जायते ज्वलनं वियोगेन ज्वलनं नश्यति तद्वत् इति यथा दृष्टान्तः तथा इन्द्रियाणां विषयैः सह संयोगो भवति यदा संयोगो भवति तदा ज्ञानं जायते श्रवणं दर्शनं स्पर्शनम् इत्यादि ज्ञानं जायते अनुभवः जायते यदा वियोगो भवति ज्ञानं न भवति इति न तु एतत्तु सत्यमेव मूर्तपदार्थयोर्विषये किन्तु अमूर्तपदार्थयोर्विषये न तु नित्यस्य अमूर्तस्य आत्मा नित्यः अमूर्तः आकाशोऽपि नित्यः अमूर्तः आकाशदृष्टान्तः आत्मार्थं दातुं शक्यते आकाशदृष्टान्तेन आत्मा अवगन्तुं शक्यते नित्यस्य अमूर्तस्य असंयोगविभागधर्मिणः तस्य संयोगविभागधर्मौ न स्तः अमूर्तस्य नित्यस्य आकाश वा अथवा चैतन्य आत्मो वा तस्य असंयोगवियोगधर्मिणः संयोगवियोगरूपभेदो नास्ति सदा एकरूप तिष्ठति संयोगजदृष्ट्याद्यनित्यधर्मवत्वं सम्भवति संयोगजन्य दृष्ट्यादि
संयोगजन्यदृष्ट्यादि अनित्यधर्मवत्वं न संभवति। न इति वाक्यस्य आदौ अस्ति, न संभवति। वाक्यादौ यो नकारः अस्ति तत् वाक्यान्ते वाक्यमध्ये वा वाक्यान्ते वा यत् क्रियापदं भवति तेन संयुज्येत। तत् नकारशब्दः क्रियापदेन संयोगः कार्यः, न शब्दस्य। नित्यस्य अमूर्तस्य असंयोगविभागधर्मिणः संयोगज इत्युक्ते संयोगजन्यदृष्ट्यादि। तत्र स्पेस् अनपेक्षितं, तत् योजनं कार्यं संयोगजदृष्ट्यादि। तत्र स्पेस् अनपेक्षितं। संयोगजदृष्ट्याद्यनित्यधर्मवत्वं सम्भवति। संयोगजन्यदृष्टिः अनित्यं भवति। कुतः? चक्षुरिन्द्रियं मूर्तं, विषयः मूर्तः, तैः संयोगः अनित्यः। संयोगवियोगौ यत्र संयोगवियोगधर्मी इन्द्रियं संयोगवियोगधर्मी इन्द्रियम्। अतएव तत्र ज्ञानमपि कादाचित्कं भवति, न तु नित्यं। ज्ञानमपि नित्यं भवति, किन्तु आत्मा अमूर्तः। अमूर्तस्य आत्मनः केनचिदपि संयोगो न भवति। तदा ज्ञानं सदा भवति। आत्मनः ज्ञानं संयोगजन्यं न भवति इत्येव। अत्र पूर्वपक्षी ब्रूते आत्मनः ज्ञानं इन्द्रियाणां यदा विषयैः संयोगो भवति तदैव ज्ञानं जायते इति पूर्वपक्षी वैशेषिकः मन्यते। किन्तु सिद्धान्ती ब्रूते आत्मनः अमूर्तत्वात् संयोगो सदा भवति, अत एव ज्ञानं सदा भवति। संयोगो सदा भवति, ज्ञानं सदा भवति, अत एव आत्मनः ज्ञानं नित्यमेव। तथा च श्रुतिः न हि दृष्टुर्दृष्टेर्विपरिलोपो विद्यते। द्रष्टुः दृष्टेः विपरिलोपः न कदाचिदप्यस्ति। द्रष्टुः दृष्टि सदा भवति। दृष्टि इत्युक्ते चैतन्यात्मैव। द्रष्टा इत्युक्ते आत्मा, तस्य दृष्टि इत्युक्ते चैतन्यमेव। आत्मनः चैतन्यस्वरूपस्य लोपो न भवति। आत्मनः चैतन्यम् इन्द्रियाणां विषयसंयोगेन न जायते इति सिद्धान्तिनः अभिप्रायः। आत्मनः चैतन्यं यथा नैयायिकः मन्यते। नैयायिकः किं मन्यते? आत्मनि चैतन्यरूपज्ञानं नास्ति। आत्मनि यद् ज्ञानं जायते तत् इन्द्रियाणां विषयैः सह संयोगे जाते सति, संयोगे सति आत्मनि ज्ञानं जायते। संयोगस्तु अनित्यः। कुतः अनित्यः? इन्द्रियाणां विषयाणां च मूर्तत्वात्। इन्द्रियाणां विषयाणां मूर्तत्वात् संयोगः अनित्यः। संयोगे अनित्ये ज्ञानमपि अनित्यम्। आत्मनि ज्ञानम् अनित्यम् इति वैशेषिकः मन्यते। सिद्धान्ती ब्रूते आत्मनः सम्बन्धः विषयैः अनात्मनः सम्बन्धः अनित्यो न भवति। कुतः? आत्मा अमूर्तः। अमूर्त आत्मा विषयान् अनात्मानं कथं जानाति? सदा जानाति। अत एव सदा ज्ञानस्वरूप एव तिष्ठति। अत एव उपनिषत् ब्रूते आत्मनः द्रष्टृत्वादिकं नित्यं ब्रूते। अत्र द्रष्टृत्वम् इत्युक्ते चैतन्यात्मा एव। आत्मनि श्रोतृत्वं, द्रष्टृत्वं, विज्ञातृत्वं, मन्तृत्वम् इत्युक्ते वस्तुतः श्रोतृत्वं द्रष्टृत्वम् इति न मन्तव्यम्। इन्द्रियजन्यश्रोतृत्वादिकम् अन्यत्, न तु इन्द्रियजन्यश्रोतृत्वं, किन्तु चैतन्यमात्रमेव। चैतन्यमेव द्रष्टृत्वमुच्यते अत्र। यथा केनोपनिषदि उच्यते श्रोत्रस्य श्रोत्रम् इति। द्रष्टुः द्रष्टा, श्रोतुः श्रोता, मन्तुः मन्ता, विज्ञातुः विज्ञाता। द्रष्टुः द्रष्टा इत्युक्ते द्रष्टृद्वयं नास्ति। एकद्रष्टा तु इन्द्रियरूपेण, द्रष्टा इत्युक्ते चैतन्यात्मा।
अवगतं द्रष्टुः द्रष्टा इत्युक्ते प्रथमद्रष्टा इन्द्रियद्रष्टा, द्वितीयद्रष्टा तु चैतन्यात्मा। चैतन्यात्मा एव द्रष्टुशब्देन उच्यते। चैतन्यात्मा एव द्रष्टा श्रोता मंता विज्ञाता इति शब्दैरुच्यते। तत्र द्रष्टा श्रोता मंता नित्यं भवति इत्युक्ते चैतन्यरूपेण नित्यं भवति इति। एतदेव अग्रे उच्यते। एवं तर्हि द्वे दृष्टि, पूर्वपक्षी ब्रूते एवं तर्हि द्वे दृष्टि द्विविधा भवति। चक्षुषः अनित्या दृष्टिः, नित्या च आत्मनः। स्पष्टं, पूर्वपक्षी अधुना स्पष्टम् अवगच्छति। द्रष्टृत्वं तु द्विविधं भवति। एकं तु चक्षुषा लभ्यमानदृष्टिः, चक्षुषी विद्यमानदृष्टि अनित्या भवति, आत्मनि विद्यमानदृष्टि नित्या भवति। तथा च द्वे श्रुति, तथैव दृष्टिद्वयं श्रोतृद्वयं मंत्रद्वयं विज्ञातृद्वयं सर्वमपि द्विविधं भवति। तथा च द्वे श्रुति, श्रोत्रस्य अनित्या, नित्या च आत्मस्वरूपस्य। तथा मति विज्ञाति, तथा मतिरपि, मति इत्युक्ते मननं, मंता, मनसः मननम् एकम्, आत्मनः मननं द्वितीयं। बुद्धेः विज्ञानम् एकम्, आत्मनः विज्ञानम् एकम्। एवं सर्वत्र बाह्यम् अबाह्यम्, एकं बाह्यम् एकम् आन्तरम्। एवं द्विविधं भवति खलु। एवं कृते एवं पर्यवस्यति इत्युक्ते सत्यं। सिद्धान्ति ब्रूते सत्यम् एवं हेव पर्यवस्यति तदेव सत्यं। तथा च इयं श्रुतिरुपपन्ना भवति। एवं कृते दृष्टिद्वये अंगीकृते एव श्रुतिः उपपन्ना भवति। दृष्टिद्वये अंगीकृते तत्र यदा श्रुतिर्ब्रूते आत्मनः श्रुतेः आत्मनः श्रोतृत्वं द्रष्टृत्वं नित्यं ब्रूते, पुनरपि न श्रोता न मंता ब्रूते, उभयमपि युज्यते। यदा नित्यं ब्रूते तद् आत्मनः स्वरूपं, यदा अनित्यं ब्रूते तद् इन्द्रियरूपम्। इन्द्रियरूपं निषेधति न श्रोता न मंता इति। इन्द्रियरूपश्रोतृत्वमन्तृत्वम् आत्मनि नास्ति इति निषेधं करोति। यदा श्रोतृत्वद्रष्टृत्वं नित्यं ब्रूते तत् चैतन्यस्वरूपेण ग्रहीतव्यं। चैतन्यात्मना द्रष्टृत्वं श्रोतृत्वं न तु इन्द्रियात्मना। यदा नित्यं ब्रूते तद् चैतन्यात्मना द्रष्टृत्वं श्रोतृत्वम् अवगन्तव्यं। यदा निषेधति न श्रोता न मंता इति ब्रूते श्रुति, तत् इन्द्रियनिमित्तं श्रोतृत्वमन्तृत्वम्। इन्द्रियनिमित्तं श्रोतृत्वमन्तृत्वादयः निषिध्यन्ते। स्वरूपभूतश्रोतृत्वादयः नित्यत्वेन अङ्गीक्रियन्ते। एवं उभयविध श्रोतृत्वद्रष्टृत्वे अङ्गीकृते सर्वं युज्यते, विरोधो नास्ति। अन्ततो गत्वा निर्णयः कृतः। सिद्धान्ती आरम्भात् यत्र कुत्रापि गच्छति, अन्यत्र कुत्रापि चर्चायां स्पष्टं वक्तव्यम् आसीत्, स्पष्टं नोक्तम्। अत एव व्यामोहः जातः। अधुना स्पष्टम्, अन्ते स्पष्टं भवति। एवं हेव तथा च इयं श्रुतिरुपपन्ना भवति। दृष्टेर्द्रष्टा श्रुतेः श्रोता इति उपपन्नं भवति। श्रुतेः श्रोता दृष्टे द्रष्टा इत्यादयः उपपन्ना भवन्ति। उपपन्ना इत्युक्ते युज्यन्ते। कथं? दृष्टेर्द्रष्टा इत्युक्ते दृष्टि इत्युक्ते इन्द्रियगतदृष्टि, तस्यापि द्रष्टा इत्युक्ते चैतन्यात्मा। तत्र दृष्टि इत्युक्ते चैतन्यमेव, द्रष्टा इत्युक्ते चैतन्यं। प्रथमदृष्टि इन्द्रियगतं दृष्टि, दृष्टि इन्द्रियगता। दृष्टेः द्रष्टा इत्युक्ते द्रष्टा तु चैतन्यात्मा, चैतन्यात्मना द्रष्टा। एवं श्रुतेः श्रोता, श्रुति इन्द्रियगता, श्रोता इति आत्मगता। एवं द्विविधे अंगीकृते सति दोषो नास्ति। लोकेपि प्रसिद्धम्, आदौ स्पष्टीकृतं, तदेव किञ्चित् विस्तरेण ब्रूते। लोकेपि प्रसिद्धं चक्षुषः। समय ಎಷ್ಟಪ್ಪ? ಅದೇ 14 ಆಗ್ತಾ ಇದೆ. ಸೊ ಇದು ನಂತರ ಹೇಳೋಣ ಏನಿದೆ. ಸೊ ಲೋಕೇಪಿ ಪ್ರಸಿದ್ಧಂ ಚಕ್ಷುಷಃ ತಿಮಿರಾಗಮಾಪಾಯಯೋ ನಷ್ಟಾ ದೃಷ್ಟಿ ಜಾತಾ ದೃಷ್ಟಿ ಇತಿ ಚಕ್ಷುರ್ದೃಷ್ಟೇರ್ ಅನಿತ್ಯತ್ವಂ ಇತಿ. ಲೋಕೇಪಿ ಏವಂ ಭವತಿ ಪ್ರಸಿದ್ಧಂ ಚಕ್ಷುಷಃ
ಚಕ್ಷುಷಃ ದೃಷ್ಟಿಃ ಅನಿತ್ಯ ಕುತಂ ತಜ್ಜಾಯತೆ ನಶ್ಯತಿ ಚ ಲೋಕೇಪಿ ಪ್ರಸಿದ್ಧಂ ಕಿಂ ಪ್ರಸಿದ್ಧಂ ಚಕ್ಷುಷಃ ತಿಮಿರಾಪಗಮ ಅಪಾಯಯೋಃ ತಿಮಿರ ಆಗಮ ಅಪಾಯಯೋಃ ಯದಾ ತಿಮಿರಂ ಆಗಚ್ಚತಿ ದೃಷ್ಟಿರ್ನಷ್ಟಾ ಭವತಿ ಯದಾ ತಿಮಿರಂ ಅಪಗಚ್ಚತಿ ದೃಷ್ಟಿರ್ಜಾಯತೆ इति चक्षुर्दृष्टेः अनित्यत्वं लोके सिद्धम् अस्तु तथा च श्रुतिमत्यादीनाम् आत्मदृष्टि तु नित्या इति किञ्चित् विवरितव्यं किञ्चित् विस्तरेण वक्तव्यं तत् श्वः वक्ष्यामि अस्तु ओम् ऐ थिङ्क् अनेन चर्चा अपि समाप्तिम् एष्यति चर्चा नास्ति किञ्चित् अस्ति अल्पमस्ति तत् श्वः वा परश्वः वा चर्चां समाप्य अग्रे गमिष्यामः ओम शांति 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 आयतु।